श्रीमात्रे नमः शिवशक्त्या युक्तो यदि भवति शक्तः न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रनन्तुं स्तोतुं वा कदमकृतपुण्यप्रभवति तनीयां सम्पांसुं तव चरणपङ्केरु अभवम् विरिञ्चिस्सञ्चिन्वन् विरचयति लोहामलं महत्यैनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्यैनं भजति भसितो दोलनविधिम् अविद्यानाम् अन्तस्तिमिरमिहरद्वीपनगरी जडानां मकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्म जलधो निमग्नानां दंस्रा मुररिपुवराहस्य भवति त्वदन्यपानिभ्याम् अभयवरतो दैवतगणः त्वमेका नैवासी प्रकटितवरा भीत्यभिनया भयात्रातुं दातुं फलमपि च समधिकं, शरण्ये लोकानां तव हि चरनावेवनि पुनौ हरिस्त्वा जन प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुष मुनीनामप्यन्तः प्रभवति मोहाय माता